हरिः ॐ श्रेयश्चाते लक्ष्मीश्चापत्यावहोरात्रे पार्श्वे नक्षत्राणि रूपमशवेनो व्यात्तम् ईषणान्येखानामं एखान सर्पालोकम् एखान व्याकुलचित्त अमुचे तव दर्शनार्थो आशीष देहि अम्बे जगन्या कृतार्थो झुंजार राष्ट्र जगन्या अवघ्या जगातो जगदंब वास करतू अमुचा मनातो। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। ध्यानावाहनं समर्पयामि। चन्दनं श्रीखण्डं चन्दनं दिव्यं गण्ढाढ्यं सुमनोहरां विलेपनं सुरश्रेष्ठं चन्दनं प्रतिगृह्यताम्। चन्दनं समर्पयामि। चन्दनोऽस्य परे अक्षदान् समर्पयामि। अहिरिव भोगैः प्रचेते बाहुञ्याया हेतिं परिबाधमानः हस्तगणोऽपिशवाभ्ययूना निपितवान् पुमान् पुमाग्गुंसाम्बरिपादुपिशवतः हरिद्रा कुङ्कुमपरिमद्रव्याणि समर्पयामि। अबिरगुलालं समर्पयामि। पुष्पसमर्पणं माल्यादेन सुगन्धेन मालत्यादेन वयप्रभो मया हृतानि पूजार्थं पुष्पाणि प्रतिगृह्यताम्। पुष्पं समर्पयामि। सकलोपचारार्तिगन्धादिभिः सम्पूज्य महानैवेद्यं निवेदयामि।